धन्यवादः। अस्ति, धन्यवादः भगिनी। यथा वयं जानीमः कालिदासेन विरचितम् इदं काव्यं। तस्य कालिदासस्य विषये किमपि ज्ञातव्यं भवति। साधारणरूपेण वयं वक्तुं न शक्नुमः यस्य पुत्रः वा कस्मिन् समये स जातः। परन्तु साधारणरीत्या वयं वक्तुं शक्नुमः यत् उज्जैन नगरी इति तस्य निवासः आसीत् इति। वयं कालिदासम् इति कविकुलगुरु इति नाम्ना ख्यातः। एकः श्लोकः वर्तते, पुरा कविना गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः अद्यापि तत्तुल्य कवेर भावात् अनामिका सार्थवती बभूव। वयं जानीमः खलु गणना कथं क्रियमाणा अस्ति। वयं साधारणरूपेण कनिष्ठिका इत्युक्ते कनिष्ठिका अङ्गुलितः आरम्भं कुर्मः, 1 2 3 4 एवं। तर्हि वयं कनिष्ठिकायाम् कालिदासं स्थापयामः। अस्ति चेत् अनन्तरं कः इति तस्य प्रश्नस्य उत्तरम् अपि नाधिगतम्। अतः अनामिकास्य कोऽपि अर्थ वाक्यविग्रहः कर्तुं शक्नोति वा? समासः अस्ति अत्र, न वर्तते नाम यस्या सा अनामिका। अस्तु, तस्य नाम नास्ति, अत्र अनामिका इति तस्य नाम सिद्धः भवति। यत्र प्रथमं वयं कालिदासं स्थापयामः, अनन्तरं कः इति प्रश्नस्य उत्तरम् अपि न लब्धम्। अत्र अस्याम् उङ्गल्यौ किमपि नाम नास्ति। अतः कालिदासस्य नाम कविकुलगुरुशिरोमणि इति नाम्ना ख्यातः। अनन्तरम् उपमा, कालिदासीया उपमा बहु ख्यातः अस्ति। उपमा कालिदासीया इति तस्य नाम। एकं रघुवंशस्य एव श्लोकं वदामि, तस्मात् भवन्तः सर्वे अधिगन्तुं शक्नुवन्ति यत् कीदृशः तस्य उपमा वर्तते इति। 6 सर्गस्य श्लोकः अयम्। सञ्चारिणी दीपशिखैव रात्रौ यं यं व्यतीयाय पतिं वरासा नरेन्द्र मार्गाट्ट इव प्रपेदे विवर्ण सस भूमिपालः। अस्य को अर्थः? सञ्चारिणी दीपशिखा, सञ्चारिणी चलन्त दीपशिखा। दीपशिखा इत्युक्ते किं? दीपस्य शिखा, लो फ्लेम। तो पुराकाले यथा वयं कोऽपि गच्छन्ति स्म तर्हि किं भवति? What we say in Hindi is mashala. I don't know the English equivalent, a lantern maybe. So यदा इन कोऽपि गच्छति, या तस्य दीपशिखा यदा यदा सा गच्छति तत्र एव प्रकाशः भवति। परन्तु यदा सा गच्छति अनन्तरं पुनः अन्धकारः भवति। तादृशमेव सञ्चारिणी दीपशिखा इन्दुमत्याः स्वयंवर विषये अयं प्रसङ्गः वर्ण्यते। कथं भवति? अत्र इन्दुमत्याः स्वयंवर अवसर वर्णनमस्ति। इन्दुमती अत्र चलन्त दीपशिखा इव वर्णिता। प्रभावः अस्याः प्रभावः वर्णितः। पतिंवरा सा इन्दुमती रात्रौ दीपशिखा इव सञ्चारिणी यं यं राजानं व्यतीयाय अधिगत। So as she was crossing with a garland in her hand, so imagine the scene that every king, each and everyone are sitting, and Indumati is coming with a garland in the hand. So when she is approaching one king, so the king's the mukham prajwalita bhavati, deepa prajwalita bhavati. परंतु यथा सह पुनः गच्छति, व्यतीयाय गच्छति, so as announced she crosses them, so they पुनः द ग्लानिर्भवति, मुखाग्नि एकं ग्लानमन्दः भवति। तादृशम् एव अस्य उपमा दीयते। अत्र यं यं राजानं
व्यतीयाय अतिथ्यगता सह स भूमिपाल नरेन्द्र मार्ग इत्युक्ते राजमार्ग। राजमार्गे ये प्रसादाः सन्ति, यदा कुत्रापि किमपि गच्छति, यदा दीपशिखा यदि सञ्चरति, तत्र यत्र यत्र गच्छति तत्र तो प्रकाशः भवति, परन्तु यदा दीपशिखा गच्छति अनन्तरं पुनः अन्धकारः अभवत्, तस्मिन् समये एव तस्य नाम भवति दीपशिखा कालिदासः। अनेन श्लोकेन तस्य नाम दीपशिखा कालिदासः इति भवति। नृपाण अस्मिन् श्लोके नृपाणां मनोभावः अति स्फुटं प्रदर्शितः। इनपि किमपि ज्ञातुम् इच्छति वा एता विषये? वयं अग्रे सरामः। कालिदासेन भवन्तः सर्वे जानीयुः अभिज्ञान शाकुन्तलं, विक्रमोर्वशीयं, मालविकाग्निमित्रम् इति त्रीणि रूपकाणि च विरचितानि। रघुवंशं, कुमारसम्भवं च इति द्वे महाकाव्ये, ऋतुसंहारं, मेघदूतं च इति द्वे महाखण्डकाव्ये विरचिते। तस्य कौशलं पद्यरचनायां तथैव नाटकेषु अपि भवति इति भवन्तः सर्वे जानन्ति। एका किंवदन्ती प्रचलति स्म, तद्विषये अहं वक्तुम् इच्छामि, यतोहि आधारभूता भवति। Kalidasa's kavyas which you told, no? Just repeat once. अभिज्ञान शाकुन्तलं, विक्रमोर्वशीयं, मालविका अग्निमित्रम. So there are three rupakam and two mahakavyam, Raghuvamsam, Kumar Sambhavam. There are two mahakavyam and Ritu Samharam, Meghadutam, Khandakavyam. Iti लिखितानि. एका तस्य विषये एका कथा वर्तते, किंवदन्ती स्यात्, सम्यक् साधु अस्ति न वा इति न जानामि, यत् सः बाल्यकाले वा तस्य तरुण्यावस्थायां सः मूढः आसीत् इति सर्वे वदन्ति। तस्मिन् राज्ये एव तस्य राजकन्या विद्यावती अथवा कुत्रापि विद्योत्तमा इति नाम प्राप्नुमः। विद्यावती वयं स्वीकुर्मः तस्य नाम। विद्यावती बहु विदुषी, बहु सुन्दरी आसीत्। तया प्रतिज्ञा कृता यत् यो नरः मां पराजयते स्म, अहं तेन सह विवाहं करोमि इति। इदानीं सुन्दरी अस्ति, राजकन्या अस्ति, तथा च विदुषी अपि अस्ति। एते गुणाः सर्वेषु न भवन्ति, अतः सर्वे विद्वांसः आगच्छन्ति शास्त्रार्थं, परन्तु सा सर्वान् पराजयति स्म। तत्र एते विद्वांसः किञ्चित् चिन्तितं, केनपि चिन्तितं यत् एतस्याः अहङ्कारः नष्टः करणीयः। एतं विचिन्त्य से मार्गं गच्छति। तस्मिन् समये एव कालिदासम् एकं वृक्षम् उपरि ते दृष्टवन्तः। सः किं कुर्वती आसीत्? सः वृक्षस्य उपरि शाखायाम् उपविश्य तां शाखाम् एव कर्तयति स्म। कियान् महामूर्खः सः वदतु, तां शाखाम् एव सः कर्तयति। अतः सः एते ये विद्वांसः गच्छन्तः सन्ति, तेन निश्चितं कृतं यत् एतेन सह एव विद्यावत्याः विवाहः कारयामः। ते येन केन प्रकारेण कारयन्ति अपि, परन्तु सा तु विदुषी। प्रथमदिने रात्रौ तौ प्रासादे उपविष्टौ स्तः। तस्मिन् समये उष्ट्राणां समूहः अधतः गच्छति। उष्ट्राणां हर्ड ऑफ कैमल। सो सः गच्छति।
विद्यावती कालिदासं पृच्छति, एतत् किं? कालिदास तो महान् मूर्खः आसीत्। सः उष्ट्र इति अपि उच्चारणं न कर्तुं शक्नोति। उष्ट्र उष्ट्र इति सः वदति स्म। सः इदानीं तु सः अवगच्छति एतत् तु महामूर्खः। तर्हि इति किंवदन्ति अस्ति यत् प्रासादतः कालिदासम् अधक्षिपति, कालिदासः पतति। परन्तु कुत्र पतति? तस्मेकं महाकाल्याः महाकाल्याः मन्दिरमस्ति, तस्मिन्नेव सः पतति। इदानीं माता काली प्रसन्ना जाता, याचस्व वरं याचस्व इति सा उक्तवती। कालिदासः तु मूर्खः आसीत्। सः चिन्तितवान्, माता पृच्छति केन पातितम् इति सा मां पृच्छति, विद्या इति सः दर्शयति। तर्हि माता उक्तवती विद्यावान् भवतु इति आशीर्वादं ददाति तथा निर्गच्छति। इदानीं स कालिदासः तु महान् विद्वानः अभवत्। पुनः स गृहं प्रति गच्छति। विद्यावती तं दृष्ट्वा एकं वाक्यं पृच्छति। इदानीं ध्यानेन शृण्वन्तु इदं वाक्यम्। अस्ति कश्चित् वाग्विशेषः, अस्ति कश्चित् वाग्विशेषः। इदानीं तु कालिदासः तु महान् विद्वान् आसीत्। एतस्मिन् वाक्ये स्थितेषु चतुर्षु पदेषु अस्ति कश्चित् वाग्विशेषः। एतेषु त्रीणि पदानि स्वीकृत्य तेन विविधानि महाकाव्यानि वा खण्डकाव्यानि विरचितानि। कथं वयं जानीमः? अहं किञ्चित् शेर् करोमि। पूर्वं एता कथा एव भवेत्, अनन्तरं पठनं यथा कुर्मः तस्मिन् समये शेर् करोमि। अस्ति कश्चित् वाग्विशेषः। तर्हि अस्ति इति शब्दस्य उपरि तः लिखितम्, अस्ति उत्तरस्यां दिशि देवतात्मा, हिमालयो नाम नगाधिराजः, पूर्वापरौ तोयनिधि विगाह्य, स्थितः पृथिव्याम् इव मानदण्डः। कुमारसम्भवः इति महाकाव्यस्य प्रथमं श्लोकः इति। इदानीं कश्चित् कान्ताविरह गुरुणा स्वाधिकारात् प्रमत्तः, शापेनास्तङ्गमितमहिमा वर्षभोगेन भर्तुः। मेघदूतं प्रथमं सर्ग प्रथमं श्लोकम्। इदानीं वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये, जगतः पितरौ वन्दे पार्वती परमेश्वरौ। इदं रघुवंश महाकाव्यस्य प्रथमं श्लोकम्। वागर्थम् अयं श्लोकं वयं पठिष्यामः। एतावत्पर्यन्तं यथा मया वार्ता वा एका कथा श्राविता, तस्मिन् कोऽपि सन्देहः नास्ति इति मन्ये। सन्देहः किमपि न करणीयम्। यदि किमपि वक्तुम् इच्छति चेत् प्रष्टुं शक्नुवन्ति। महोदय विशेषः विशेष इति स्वीकृत्य किमपि तेन न लिखितं, परन्तु अस्ति कश्चित् वाक् इति त्रीणि पदानि स्वीकृत्य तेन काव्यानि लिखितानि। त्रीणि अपि विशेषः भवति। आम्, त्रीणि काव्यानि। अस्ति कश्चित् वाक् विशेषः। So just because I want to come to this particular sentence, I had told you the background in a form of a story. How this thing happened. Asti kaschit vak visheshaha. Dhanyavadah. Okay. Now we are starting the Raghuvamsa Mahakavyam. Prathamam shlokam. Bhavantah sarve अन्वयः जानन्ति खलु? तस्मिन् विषये मया किमपि न वक्तव्यं भवति इति चिन्तये। आं महोदय। अस्तु।
द्रष्टुं शक्नोति वा? आम् महोदय। वाक्येषु अन्वयरचना भवन्तः सर्वे इति दृश्यमानः अस्ति वा? आम्। दृश्यते। अस्तु। सम्यक् दृश्यते। वाक्यं वाक्ये क्रियापदं भवति, कापि एका क्रिया भवति, तस्य अन्वयः वयं सर्वदा वदामः, अन्वयः कुर्मः, अन्वयः कुर्मः। अन्वयः इत्युक्ते किम्? अन्वयः इत्युक्ते सम्बन्धः, क्रियया सह पदानां सम्बन्धः इति अन्वयः। कारकाणि, षड् कारकाणि सन्ति अस्माकं व्याकरणे: कर्ता, कर्म, करणं, सम्प्रदानम्, अपादानं तथा च अधिकरणम्। एते षड् कारकाणि सन्ति। एतानि कारकाणि वयं विभक्तिमाध्यमेन दर्शयामः। यदा कर्ता अस्ति चेत् प्रथमा विभक्तौ भवति, अथवा कर्मणि अस्ति चेत् तृतीया विभक्तौ भवति। कर्मपदम् अस्ति चेत् द्वितीया विभक्तौ भवति, करणम् अस्ति चेत् तृतीया विभक्तौ भवति, सम्प्रदानं चतुर्थी, अपादानं पञ्चमी, अधिकरणं सप्तमी। अत्र षष्ठी विभक्ति नास्ति। किमर्थं? परन्तु षष्ठी विभक्ति कारकं नास्ति। अहम् एकम् उदाहरणं दर्शयामि, वदामि। राजपुत्रः गच्छति अथवा दशरथपुत्रः गच्छति। कः गच्छति? दशरथः गच्छति वा पुत्रः गच्छति? अत्र तु पुत्र एव गच्छति, दशरथः न गच्छति। दशरथस्य क्रियया सह कोऽपि सम्बन्धः नास्ति। अतः अयं शब्दः षष्ठी ये विभक्ति सन्ति अस्ति चेत् तस्य कोऽपि क्रियया सह सम्बन्धः नास्ति, अतः तस्य कारकम् इति नास्ति। So it is not called a karakam because it is not directly relating to the kriya pada or the kriya directly. So we are having 6 karakas, and these are explained or by vibhaktis: prathama, dvitiya, tritiya, chaturthi, panchami and saptami. And of course sometimes, when depending on the situation, we use sambodhana prathama, but the sambandhah asti chet tasmin samaye vayam षष्ठी विभक्तेः प्रयोगं कुर्मः। क्रिया अन्वयः रचना कथं करणीयम्? कृपया सर्वे म्यूट भवन्तु, अन्येषां कृते डिस्टर्बेंस मा भूत् इति। महोदय प्लीज म्यूट विद्या भगिनी ऑडियो। अहं करोमि भ्राता। आदौ कोऽपि अन्य अपि म्यूट् मध्ये न अस्ति। ज्योत्स्ना भगिनी, अहं भगिनीं को-होस्ट् करोमि वा? मां करोतु भ्राता। तेजल म्यूट् करोतु कृपया। धन्यवादः। अस्तु, इदानीं वयं किञ्चित् अन्वयविषये ज्ञानं प्राप्नुमः। कथम् अन्वयः वयं कुर्मः? साधारणरूपे ये एतावत् पर्यन्तम् अन्वयः न कृतः। रामः पाठं पठति। अत्र अस्मिन् वाक्ये क्रियापदं किं? पठति इति क्रिया अस्ति। इदानीं पठति इति क्रियापदं स्वीकृत्य वयं तं क्रियापदं प्रश्नान् पृच्छामः। कः पठति? रामः। कः पठति? रामः। क्रिया तत्र कर्ता दर्शयति। कं पठति अथवा किं पठति? पाठं पठति। एते आकांक्षा माध्यमेन वयम् अन्वयः कर्तुं शक्नुमः। प्रश्नान् वयं पृच्छामः क्रियापदं। We ask question to the kriyapadam and we get different answers. We take kim shabda as a main point, and depending on its genders, masculine, feminine, or napunsakling, we use the different padam like kam asti, va kam asti, va kim asti. Depending on the situation, we use that if we know the answer. And if we don't know the answer, we generally use as a kim. Kam patati. Now, I will take another step ahead. Ayachat vipraya nrupodhenum, because now we understood, because one is after then karta, karma, kriyapadam, it is one after another. So it is difficult. It is very easy to understand.
But why we are to doing the Anvaya? Because in the shloka, this will not be in the same, because it depends on the chandas. Now, ayachat vipraya nrupodhenum. Idamapi vakyam. Atra pashyantu, atra ayachat iti vayam kriyapadam svikurmah. Kaha ayachat? अत्र कोऽपि वदति वा? मया लिखितमस्ति, कृपया पठतु कोऽपि। नृपः अयच्छत्। नयः नृपः अयच्छत्। काम् अयच्छत्? धेनुम् अयच्छत्। तर्हि कस्मै अयच्छत्? विप्राय अयच्छत्। उत्तमं। तर्हि कः अयच्छत्? काम् अयच्छत्? कस्मै अयच्छत्? So by using three questions, we got the total anvaya. Nripaha dhenum vipraya ayachat. So we just have to question the kriyapadam, and whatever the replies we get, we are just putting as per the rule. Generally, what we do, first the karta, then karma, and sampradhan, karanam, adhikaranam, and accordingly. So the first step is to identify the kriyapadam, and then the questioning starts. Now, second one. Balaha phalam khaditva kshiram pibati. Pibati iti kriyapadam. Now, Jyotsna Bhagini कृपया पठतु. कः पिबति? कः पिबति? बालः पिबति. इदानीं किं पिबति? किं पिबति? क्षीरं पिबति. किं कृत्वा पिबति? खादित्वा पिबति. किं खादित्वा पिबति? फलं खादित्वा पिबति. बालः फलं खादित्वा क्षीरं पिबति. उत्तमं. So by using these steps, we can understand and we can form anvaya of the particular shloka. So anvaya, why it is required? So that we can understand a particular shloka better. Because in anvaya, it will not be as Ramaha Graham Gacchati. It will not be like that. Gacchati may be in the second stanza and Rama may be somewhere in the first stanza. यथा मया पूर्वमुक्तं या श्लोकद्वयं मया अत्र स्थापितं पुरा कविना गणना प्रसंगे तनिष्ठिकाधिष्ठित कालिदासः अद्यापि तत्तुल्य कवेर भावात् अनामिका सार्थवती बभूव. अस्य श्लोकस्य अर्थः स्वयं ज्ञातवन्तः इदानीं मन्ये. इदानीं कालिदास्य उपमा कीदृशी आसीत् इति संचारिणी दीपशिखे वरात्रो यं यं जतीयाय पतिं वरासा सः पतिं वरम इच्छति वर्तुम इच्छति. सो स्वयंवरः अस्ति, सः पतिं वरा. दीपशिखा इव स संचरति, like moving lantern or moving flame. So when she approaches the king, her face, the king's face lightens up like as it been lit by a flame, like a deepa. But when she crosses them, again their faces are covered in the darkness. Narendra Margatta iva prabede vivarna bhavam sasa bhumipalaha. Hindi kavita eka api maya labdha kutrapi. यह हिंदी भाषां पठितुम् इच्छन्ति तेषां कृते. राजमार्ग संचरण कर रही दीप शिखा से इंदुमती, वर्ण हेतु आए जिस वर को छोड़ बढ़ चली मानवती. उस नरेंद्र का हुआ मुदित मुखमंडल सद्य कांति विहीन, दीप शिखा रथ बढ़ जाने से प्रथ प्रसाद हुआ ज्यों दीन. ये कहीं से मैंने कई कविता लिखी मिली है मुझे, मैंने नहीं लिखी. So I thought it better to share. So it is a very beautiful upma given to Indumati when she was proceeding, and by this shlok the Kalidasa got the upadhi of Deepashikha Kalidasa. यथा पूर्वमुक्तं कालिदासेन एतानि महाकाव्यानि रूपकाणि लिखितानि सन्ति. इदानीं रघुवंशम् इति महाकाव्यं.
रघुवंशम् इत्युक्ते किम्? रघुणा वंशं वर्णयते यस्मिन् तत् काव्यम्. So this kavyam which denotes or explain the Raghuna anvasha Raghu king ye Raghuna king Rajanah santi teshan varnam kriyamanam asti. Adau kim bhavati mangalacharanam bhavati शिवस्तुति वागर्था विव संपृक्तौ इति श्लोकेन सह आरंभं करोति. 19 सर्गाः सन्ति अस्मिन् महाकाव्ये. बहुभिः विद्वद्भिः व्याख्या क्रियमाणा अस्ति, परन्तु मल्लिनाथ सुरिणा लिखिता संजीवनी टीका प्रमुखं व्याख्यानम्. यत्र कुत्रापि भवन्तः पठितुम् इच्छन्ति चेत् सर्वत्र एव लभ्यते. 32 राज्ञां वर्णनं कृतमस्ति. मनु आरभ्य, मनु प्रथमं राजा, तस्मात् आरभ्य अग्निवर्ण अन्तिमं राज्ञम् इति अर्थः अस्ति. प्रत्येकस्मिन् स्वर्गे किं किं कस्य कस्य वर्णनं दीयते. ती लघु किञ्चित् मया लिखितमस्ति. यदा भवन्तः इच्छन्ति अहं पठामि. प्रथम सर्गे किम् अस्ति? रघुराज्ञां वर्णनं. रघु इत्युक्ते किं, कथं सा आसीत्? रघुराज्ञाम् इति रघुकुले जाता राज्ञां वर्णनं. दिलीपस्य वसिष्ठ आश्रम प्रतिगमनं. द्वितीय सर्गे नन्दिनी वरप्रदानं. तृतीय सर्गे रघोः जन्म, तस्य बाल्यावस्था, शिक्षणं, दिलीपस्य अश्वमेधयागः, रघु इन्द्रयोः युद्धः, दिलीपस्य वानप्रस्थाश्रमः. चतुर्थे सर्गे रघोः राज्यभारं, रघु दिग्विजयः, भरतखण्डस्य विवरणम्. पंचम सर्गे रघोः यागः, अजस्य जननं, वर्धनम्, इंदुमती स्वयंवरस्य कृते अजस्य प्रयाणम्. That is what I was telling. इंदुमती स्वयंवर. षष्ठ सर्गे इंदुमती स्वयंवरः, राज्ञां वर्णनं. ये राजानः तत्र आगताः सन्ति तेषां वर्णनं. दीपशिखा कालिदास. अयं श्लोके अस्य श्लोकेन अनेन श्लोकेन सः कालिदास दीपशिखा कालिदास उपाधि अधिगतम्. सप्तमे सर्गे अज विवाहः, गंधर्वैः युद्धं, जयं च, अजस्य राज्याभिषेकः. अष्टमे सर्गे दशरथस्य जननम्, इंदुमती मरणम्, अजस्य विलापः. नवम सर्गे दशरथ राज्यं, तस्य तिसॄणां राणीनां वर्णनं, श्रवणकुमारस्य मरणं तथा श्रापः. दशम सर्गे पुत्रकामेष्टि-यागः, श्रीराम जननम्. एकादश सर्गे बालकाण्डस्य कथा, ताडकावधं, सीता स्वयंवरं, परशुरामेण सह मेलनम्. द्वादश सर्गे वनवासः, रावणवधः. त्रयोदश सर्गे पुष्पक प्रयाणम् अयोध्यां प्रति. चतुर्दश सर्गे श्रीरामस्य पट्टाभिषेकः, सीता परित्यागः. पंचदश सर्गे लवकुशयोः जननं, सीतायाः अग्निपरीक्षा, रामस्य वैकुण्ठागमनम्. षोडशे सर्गे कुशस्य अयोध्यां प्रति पुनरागमन, कुश-कुमुदवती विवाहः. सप्तदश सर्गे कुशपुत्र अतिथेः राज्यभारः. अष्टादश सर्गे अतिथेः वंशीयाः 21 राजानः तत्र वर्णिताः. नवदश सर्गे अग्निवर्णस्य दुराचारः, मरणम्. अन्तिम सर्ग अस्माभिः प्राप्तम् इति. इदानीं श्लोकस्य अध्ययनं वयं कथं कुर्मः? आदौ श्लोकं वयं स्वीकुर्मः. आदौ वयं पदच्छेदं कुर्मः. एकनिमिषम्. पदच्छेदः कुर्मः, तस्मात् सन्देहविषये किञ्चित् ज्ञानं प्राप्नुमः. श्लोकस्य सामान्यार्थः किं भवति इति वयं जानीमः. वाक्यविश्लेषणं कुर्मः. पदानां वाक्यविश्लेषणं, विभक्ति का विभक्ति अस्ति तस्मिन् विषये चर्चा भवति. इदानीं
आकांक्षाक्रमेण अन्वयरचनां कुर्मः। यथा मया पूर्वम् उक्तम्, आकांक्षाक्रमेण प्रश्नान् माध्यमेन वयम् अन्वयः कुर्मः। इदानीं व्याकरणांशाः, ये पदानि सन्ति तेषां व्याकरणांशः कथं भवति। यदा अकारान्त आकारान्त पुल्लिङ्ग स्त्रीलिङ्ग अस्ति वा समासः अस्ति चेत् तस्य विवरणं वयं कुर्मः। यदा अलङ्कारः छन्दः यदा भवति चेत् तस्य अपि वयं चर्चा कुर्मः। यत्र कुत्रापि विशेषांशाः सन्ति तस्यापि विवरणं वयं कुर्मः। अस्तु, एतावत्पर्यन्तं कोऽपि प्रश्नः अस्ति वा? एतावत् तु आरम्भः अपि मया न क्रियते, केवलं वार्तामेव मया श्राविता। अस्तु, तर्हि प्रथमं श्लोकं वयं प्रतिगच्छामः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। बहु प्रचलितः अयं श्लोकः। सर्वे विदुषाणां जिह्वाग्रवर्ती अयं श्लोकः इति वयं वक्तुं शक्नुमः। चलचित्रेषु अपि श्रूयमाणः अयं श्लोकः, गीतेषु वा वयं सर्वत्र अत्र विद्यते। तत्र वयं किञ्चित् चर्चां कुर्मः। एकवारं यदा कोऽपि गातुम् इच्छति मया सह अनुगायतु। अहम् एकवारं गायामि, भवन्तः सर्वे अनुगायन्तु। हाँ, सर्वे गायन्तु यतोहि तत्र मङ्गलाचरणम् अस्ति। भवन्तः सर्वे गायन्तु। वागर्थाविव सम्पृक्तौ। अहं गायामि, भवन्तः सर्वे अनुगायन्तु। म्यूट मध्ये म्यूट भवन्तु, अनुगायन्तु। अस्तु, वागर्थाविव सम्पृक्तौ वागर्थ वदतु। वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। बहु उत्तमः अयं श्लोकः। मह्यं बहु रोचते। रघुवंशस्य सर्वाः श्लोकाः मह्यं बहु रोचते। कालिदासस्य उत्तमा किं वदामि, शैली इति वक्तुं शक्नोमि। तत्र वयं किम् अस्ति इति वयम् आदौ जानीमः। मङ्गलाचरणं, मङ्गलाचरणस्य त्रयः प्रभेदाः। इदानीं कोऽपि मा लिखतु, अहं प्रेषयिष्यामि, चिन्ता मास्तु। आदौ ध्यानेन शृण्वन्तु। त्रिभिः मङ्गलाचरणं कथ्यते। So there are three types of Mangalacharanam in the Sanskrit Vangmayam. Ashir Namaskriya Vastu Nirdeshah. Ashi Ashirvadam Dadati Prathamam Shloke. Kavi Eva Ashirvadam Dadati Sarve Sukhinam Bhavantu Tadarsham Eva. Namaskriya Pranamati Devam Pranamati Tata Sakshat Vastu Nirdeshah Karoti. The plot the Pradarshayati. So what is going to happen in this particular kavyam? I am just like giving you a hint about it. Like in the first shloka, Asti Ustaratsyam Dishi Himalaya Nam Nagadhiraja was directly is a plot, like the Vastu Nirdesha. Then Namaskriya Atra Vagartha Viva Sampruktav Vagartha Pratipattaye Jakataha Pitarau Vande Parvati Parameshwarau. So this is a Shivastuti. By the Shivastuti, he starts his writing of this particular thing. Now, Padacheda and Sandhi. Who will help me? करोमि वा? हाँ, भवानी भगिनी आरम्भं करोतु। हरि ओम महोदय। ये वीडियो उद्घाटिताः सन्ति तेषामेव अहं तान् एव महावयामि। प्रथमं अहम् इदानीम् एतावत् पर्यन्तम् एव स्थापयामि, दृष्ट्वा मा वक्तव्यम्। इदानीं वदतु। वागर्थाविव सम्पृक्तौ। वागर्था वाक् अधिकम् अर्था
आदौ पदानि विवक्षतु। आदौ पदानि किं, कानि कानि पदानि सन्ति इति वदतु। एकनिमिषं सा प्रयत्नं करोति, अन्य अपि करोतु। वागर्ताविव सम्पृक्तौ वागर्त प्रतिपृत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। उत्तमं। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। उत्तमम्। इदानीं सन्धिविषये किञ्चित् ज्ञानम् अस्मान् ददातु। वागर्थ वाक् अधिकम् अर्थ जष्ट्व सन्ति। पुनः एकम् इतोपि अधिकम् एकसन्धि अस्ति। वागर्थ अविव नास्ति। अन्य कोऽपि न, सा प्रयत्नं करोति। एकमेकं कृत्वा सर्वे वदेयुः। वागर्थाविव वाक् अधिकम् अर्थ। वाक् अधिकम् अर्थ कः समासः? विस्मृतवती महोदय। वाक् च अर्थ च वागर्थौ द्वन्द्वसमासः। इतरेतर द्वन्द्व। वागर्थौ इति आगच्छति। वागर्थौ अधिकम् इव। इदानीं वदतु। वागर्थौ अधिकम् इव। औ अधिकम् इ। यान्तवादेशः। वागर्था विव सन्ति। यान्तवान्तादेशः। यान्तवादेशः सन्ति। सम्पृक्तौ अत्र सन्धि नास्ति। पुनः वाग् अधिकम् अर्थ वागर्थ प्रतिपृत्तये। अस्मिन्नपि सन्धिः नास्ति। अस्ति नास्ति वा? न, वागर्थ एव सन्धिः अस्ति, जष्ट्व सन्धि। अनन्तरं कापि सन्धिः नास्ति अत्र। नास्ति। जगतः पितरौ वन्दे। अत्र कोऽपि सन्धिः नास्ति। अस्ति। ध्यानेन पश्यन्तु। अस्ति जगतः अधिकं पितरौ सन्धिः अस्ति। भगिनी वक्तुं शक्नोति वा का सन्धिः? अहं वदामि महोदय। उपद्मानीया महोदय। उपद्मानीया अस्ति। पितरौ तु एकशेषसमासः अस्ति। जानामि भगिनी, भवती सर्वत्र सर्वं जानाति, परन्तु अन्येभ्यः अपि अवसरं दातव्यं खलु। एकमेकं कृत्वा अहं पृच्छामि यत् अस्तु। जगतः पितरौ विसर्गस्य उपद्मानीयः। इदानीम् अग्रे भवानी भगिनी अग्रे। अत्र वन्दे पार्वती परमेश्वरौ कोऽपि अस्ति। पार्वती परमेश्वरौ अस्मिन् पदे अस्ति। अस्ति पार्वती परमेश्वरौ समासः जानामि। न, सन्धिः अपि अस्ति। समासः तु अस्ति एव, सन्धिः अपि अस्ति। न जानामि महोदय, भवान् वदतु। गिरिजा भगिनी वक्तुं शक्नोति वा? परम अधिकं परम प्लस् ईश्वर। परम अधिकम् ईश्वर गुणसन्धि। परमेश्वरौ। इदानीं ज्ञातवती। इदानीम् अवगन्तुं शक्नोति खलु। वागर्था विव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। द्वन्द्वसमासः अस्ति खलु। पार्वती परमेश्वर। सामान्यरूपेण अद्य वयं सामान्यार्थ आदौ पश्यामः। अत्र वन्दे इति क्रियापदं। कः वन्दे? अत्र तु कालिदासः वन्दे। कौ वन्दे? पार्वती परमेश्वरौ। पार्वती परमेश्वरौ वन्दे। कीदृशौ तौ? अधिकम् अर्थ वागर्थौ संयुक्तौ
हाँ, वागर्थौ संपृक्तौ। इदानीं कीदृशौ किमर्थं वन्दे? किमर्थं वन्दे? पुनः पश्यतु। जगतपितरौ। किमर्थं वन्दे? प्रतिपत्तये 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 वागर्थ ज्ञानार्थं प्रतिपत्तये। वाक्च सम्यक् अर्थस्य ज्ञानार्थं सामान्य अधि प्रतिपत्ति भवेत् इति कारणेन अहं वन्दे। पुनः कीदृशौ तर्हि पितरौ पार्वती परमेश्वरौ कीदृशौ पितरौ? कस्य पितरौ? जगतः पितरौ। यौ शब्द अर्थौ इव सर्वदा परस्पर समवेतौ। समवेतौ अटैच्ड विथ ईच अदर। अस्माकं ग्रन्थेषु उल्लेख्यते यत् वाचः इति तस्य देवी अस्ति, आराध्या अस्ति पार्वती। अर्थस्य देवः अस्ति शिवः। यथा शिवशक्तिः समवेता भवति तादृशम् एव वाक्च अर्थश्च संपृक्त मम वाक्च अर्थश्च इदं तस्य प्रतिपत्ति भवेत्। एतत् महाकाव्यं अहं लेखितुं प्रयत्नं करोमि। तस्य कृते वाक्च अर्थश्च भाषायाः शब्दस्य ज्ञानम् आवश्यकं। तस्य सम्यक् अर्थस्य अपि प्रतिपत्ति भवेत्। एतस्य अपि आवश्यकम्। एतस्मिन् कारणे अहं तं वन्दे। वागर्थौ प्रतिपत्तये अहं वन्दे। शब्दार्थयो सिद्ध्यर्थं। कथं किमर्थं वन्दे? शब्द अर्थयोः सिद्ध्यर्थम अहं वन्दे। इदानीं वाक्यविश्लेषणम् अद्य पूर्वं भगिन्या कृतं। क्रियापदं वन्दे। आदौ वयं किं कुर्मः? यदा अस्ति चेत् विभक्ति आदौ वयं स्थापयामः। इदानीं कोऽपि वदति वा? इदानीं गिरिजा भगिनी वदतु। वागर्थाविव विभक्ति का विभक्ति अस्ति? संपृक्तौ। प्रथमा विभक्तौ प्रथमा विभक्तौ नास्ति। कानि कानि पदानि सन्ति प्रथमा विभक्तौ? द्विवचनं। द्वितीया विभक्ति द्विवचनं खलु? वागर्थौ। भवती वदतु प्रथमा विभक्तौ कानि कानि पदानि सन्ति? प्रथमा विभक्ति नास्ति तत्र। द्वितीया विभक्ति द्विवचनम् अस्ति खलु? वागर्थौ। कः वन्दे? अहं वन्दे। अहम् इति अध्याहार करणीयं खलु? तर्हि प्रथमा विभक्तौ अहम् इति अध्याहार्तव्यम्। इदानीं द्वितीया विभक्तौ? द्वितीया विभक्तौ वागर्थौ संपृक्तौ पार्वती परमेश्वरौ पितरौ। उत्तमम्। इदानीं तृतीया विभक्ति अस्ति? नास्ति। चतुर्थी? वागर्थ प्रतिपत्तये। वागर्थ प्रतिपत्तये। पंचमी? पंचमी जगतः षष्ठी। षष्ठी। जगतः षष्ठी। उत्तमं। तर्हि एतावत् ज्ञानं प्राप्नुमः। क्रियापदं वन्दे। तृतीया विभक्ति अस्ति संपृक्तौ पितरौ पार्वती परमेश्वरौ। चतुर्थी विभक्ति वागर्थ प्रतिपत्तये। षष्ठी विभक्ति जगतः अव्ययं वागर्थाविव। कथम् अव्ययं भवति वयम् अग्रे पठिष्यामः। इदानीम् एकेन चित्रेण माध्यमेन मया इति आकांक्षा स्थापिता। कथं वयं कर्तुं शक्नुमः? वन्दे इति क्रियापदं वयं स्वीकुर्मः। आदौ कर्ता कः करोति वन्दनम्? अहं वन्दे। प्रयोजनं किं? वागर्थ प्रतिपत्तये इति प्रयोजनं। कर्मं कौ वन्दे? पार्वती परमेश्वरौ अहं वन्दे। ततः पितरौ कीदृशौ तौ? पितरौ
अत्र अभेदः वर्णते माता च पिता च पितरौ so both of them out of both we can have as pitarau okay एकशेष समासः इदानीं पितरौ अस्य विशेषणमस्ति संपृक्तौ कीदृशौ तौ संपृक्तौ they are attached with each other कस्य पितरौ जगतः षष्ठी संबंधः जगतः इदानीम् उपमान कीदृशं वागर्थाविव संपृक्तौ so how do we proceed aham vagartha pratipattaye now the third one vagarthaviva sampraktau jagatah pitharau parvati parashmeshwarau vande avagachanti va sarve so now we are doing the question I showed you by using a diagram how this happens, right? Now we'll do the akanksha kramena anvayah. Vande namami अथवा प्रणमामि. कः वन्दे अहम् अत्र अध्याहर्तव्यम्. हाँ मीना मातु पठति वा? अनम्यूट भवतु. पठामि वा? एकनिमिषं मीना भगिनी तु न मम माता अस्ति. वन्दे नमामि. कः अहं कौ पार्वती परमेश्वरौ उमा महेश्वरौ कीदृशौ जगतः पितरौ लोकस्य पुनः कीदृशौ संपृक्तौ नित्यसम्बन्धौ कौ इव कथं संपृक्तौ वागर्थौ इव किमर्थं वन्दे वागर्थ प्रतिपत्तये शब्दार्थयोः सिद्ध्यर्थम् अवगच्छन्ति वा सर्वे? हाँ अत्र कोऽपि सन्देहः अस्ति चेत् पृच्छन्तु. अन्वयः अस्माभिः क्रियमाणमस्ति. अत्र अन्वयं यथा वयं कुर्मः तस्य अन्वयार्थः अपि भवति. अहं वागर्थौ इव शब्दार्थौ अनयोः नित्यसम्बन्धः भवति. So as soon as we speak something, it has a meaning of it, right? So unless and until it has a meaning, we are not supposed to speak anything. So these are called nitya sambandha. Now, if these are nitya sambandha, there may be some items which are anitya sambandha, like jala chandana. So we can use them separately and we can use them at the same time. So they are not have a nitya sambandha. हम लोग उसको साथ में भी उपयोग कर सकते हैं और अकेले खुद भी उपयोग कर सकते हैं. चंदन का अलग से करें और पानी का अलग से करें. ऐसे ही चंद्र मेघयोः, मेघ के साथ में चंद्र होना जरूरी नहीं है, लेकिन यदि हुआ तो चंद्र मेघयोः अपि संबंधः भवति. पृथक पृथक अपि वयं द्रष्टुं शक्नुमः. मेघः अस्ति तत्र चन्दनः चन्द्रः नास्ति, चन्द्रः अस्ति तत्र मेघः नास्ति, एवमपि भवितुं शक्नोति. अत्र अनित्यसम्बन्धः अत्र अस्ति. इदानीं सम्पृक्तौ, युक्तौ, संयुक्तौ, जगतः पितरौ. So how do we say जगतः पितरौ? जननी, जगज्जननी तथा जनकः. So सर्वस्य लोकस्य जननी तथा जनकः अथवा पिता, जगतः पितरौ. So अनयोः इष्टार्थ प्रदान शक्तिः अस्ति. So they are capable of blessing ourselves with so that we have we can develop the speech or the word as well as meaning. I'll have a proper command of our word and meaning for the use in the particular Raghuvamsam
in this sense. Parvati Parameshwaro, Gauri Shambhu, athva Uma Maheshwaro. What we are doing here is we are taking each and every padam and we are making a equivalent or synonyms. We are taking side by side. So when we will do the bhavartha, we will just take the synonyms and we will just write the synonyms, keeping in mind the same vibhakti. That is why we had done the vibhakti part in the beginning. We have to be very careful in using the vibhakti. It should not change. Okay. Vande, vande, abhivadaye. Right. So we have got the padani and the equivalent artha of each and every pada. Now we are starting the anvayah. Aham vagartho iva samprukto jagatah pitaro parvati parameshwaro vagartha pratipattaye vande. Pashyatu atra anvaya yada vayam kurmah tasya padanam parivartanam na bhavati. We cannot add or change the padam, right? We can just aham, because it was adhyahara, we just put it in the bracket, but we should not change what is already given in the shloka. We can just put them here and there so that we can understand the padam, the shlok better. It is just like that. We cannot change. We cannot just replace one word with another word. Okay. Now, idanim bhavartha. Now, what is a bhavartha? What I had said previously. Aham shabdarthayo samyak jnanartham nityayukto samsarasya athva lokasya mata pitaro shiva shivau athva uma maheshwaro pranamami. Tayoho prasadena mai kavyarachana shakti bhavatu iti आशीर्वादं संप्राप्य अहम अग्रे गन्तुम् इच्छामि. अस्तु. इदानीं अनेक विद्वांसः पार्वती परमेश्वरौ इत्यस्य पदस्य बहु अर्थाः क्रियन्ते. साधारणरूपेण पार्वती परमेश्वरौ इति वयं जानीमः, उमामहेश्वरौ. परन्तु अन्यदपि विग्रहवाक्यं क्रियन्ते यत् पार्वतीपः रमेश्वरः. पार्वतीपः इत्युक्ते पार्वतीं पाति अथवा पालयति, सः पार्वतीपः. रमेश्वरः पार्वतीपः इत्युक्ते शिवः. रमेश्वरः इत्युक्ते रमायाः ईश्वरः, रमेश्वरः विष्णुः. तर्हि पिता च पितरौ अपि भवेत् खलु. ऋकारान्त शब्द पिता पितरौ पितरः. पिता च पितरौ. सो अहम शिव विष्णु अपि नमामि इति भवितुम् अर्हति. पुनश्च अन्य विद्वांसः कथयन्ति एतदपि भवति पार्वती परः मेश्वरः. पार्वती परः अथवा श्रेष्ठ यस्य कृते सः. पार्वती परः अथवा श्रेष्ठः यस्य कृते सः शिवः. मेश्वरः मायाः ईश्वरः मेश्वरः पुनः विष्णु. तर्हि शिव विष्णुम् अहं नमामि इति अपि अर्थः भवति. So depending on the situation, the Vidvamsaha has taken 3 different meanings. But actually going by that particular shloka, because Vak and Artha have a Striling and the Pungad Bhava. So Vak is a Striling Shabda and Artha is the Pulling Shabda, and accordingly we take Parvati and Parameshwara as a Uma Maheshwara. Okay, we take this only because although this has been differently described by different Vidvansa, intelligent people, but because of that, like Vag and Artha, because they are Samprukto as per Vagartho. So because Vaka is a Striling Shabda, we can attach that to Parvati, and Artha, Pulling Shabda, we can attach with Shiva. So Vagartho will be Uma Maheshwaro, Shiva Shivau iti. अवगच्छन्ति वा सर्वे? एतावत् पर्यन्तं कापि शङ्का अस्ति? न महोदय.
महोदय मेश्वर इत्युक्ते मायाः ईश्वर मा इत्युक्ते अस्ति खलु लक्ष्मीः अन्य नाम अस्ति मा रमा मा एतानि सर्वाणि नामानि सन्ति मायाः ईश्वर मेश्वरः इदानीं समासः के समासः अस्ति भवन्तः वक्तुं शक्नोति वा ये अधीतवन्तः समासान् अधीतवन्तः वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ कः प्रयत्नं करोति कोऽपि अहं करोमि भवत्याः नाम किम् मम नाम भाग्यश्री आम् मुखं दर्शयतु अस्मान् आशीर्वादं ददतु अनन्तरं वदतु स्वागतं वदतु वागर्ता इव केवलसमासः कथम् आगच्छति कथम् आगच्छति विवृणोतु वागर्तो इव केवलसमासः वाक् अर्थः वाक् च अर्थः च वागर्तौ द्वन्द्वसमासः उत्तमम् अनन्तरं दृष्ट्वा मा वदतु केवलं अत्र स्क्रीन् मध्ये पश्यतु तथा वदतु वागर्त टिप्पणी मा पश्यतु आम् महोदय धन्यवादः सम्पृक्तौ वागर्त प्रतिपत्तये अस्यापि अस्ति समासः अस्ति वागर्थ प्रतिपत्तये वागर्त मां पश्यतु टिप्पणी मा द्रष्टव्या चतुर्थी विभक्ति अतः महोदय वागर्त प्रतिपत्तये वागर्ताय अर्थश्च वाक्च अर्थश्च अनयोः कः समासः द्वन्द्वसमासः वागर्थौ इति वयं पदं प्राप्नुमः खलु इदानीं प्रतिपत्ति वागर्थौ इत्य प्रतिपत्ति षष्ठी तत्पुरुष कथं भवति अस्य विग्रहः कथं भवेत् वागर्तस्य द्विवचने वागर्तम् द्विवचने वागर्थयोः प्रतिपत्तिः वागर्तयोः षष्ठी तत्पुरुषः महोदय वागर्तयोः आम् षष्ठी द्विवचनम् वागर्तयोः प्रतिपत्तिः ओके वागर्थयोः प्रतिपत्ति चतुर्थी अस्ति चेत् तस्यै अनन्तरं जगतः पितरौ माता च पिता च प्रथमा विभक्ति एकशेष समासः उत्तमम् अनन्तरं पार्वती परमेश्वरौ पार्वती च परमेश्वरः च द्वन्द्वसमासः महोदय उत्तमम् इतरेतर द्वन्द्वसमासः उत्तमम् महोदय अत्र वागर्ताविव अत्र यान्तावान्ता नास्ति वा सन्धेः अस्माभिः पूर्वं समाप्तं वागर्थाविव अत्र अयादिसन्धिः भवति परन्तु इदानीम् एकं विशेषबिन्दुः अस्ति इव इति पदेन सह समस्यते वागर्थौ इव इति पदम् अस्ति चेत् इव इति पदम् अस्ति तेन सह यदा समस्यते चेत् यलोप न भवति now you are confusing between samasa and sandhi right so vagartha viva samprukto vagarthau iva idanim au adhikam I tarika ava iti adesha bhavati right av adesha bhavati vagartha viva tari vagartha viva bhavati so now what I am trying to say is when there is a iva
we can use a samasa with the iva shabda, vagarthau iva. Now you can, if you can see that, generally what is there in the samasa, we are dropping the vibhakti pratyaya, right? The dvitiya ramaha or whatever, we are making two padam, nama padam, and we are dropping the vibhakti pratyaya of both. But here, if you can see, vagarthau iva iti likitam asti. Dvitiya vibhakti asti yatra. When you are seeing such vibhakti in the samasa, it is called kevala samasa. Right? There are some special usage of this. It is like aluk samasa. Aluk samasa. So, like Yudhishthiraha. Yudhi iti saptami vibhakti asti. Yudhishthiraha. So, we are using Yudhishthiraha because as a samasa padam, samasta padam. But it has a saptami vibhakti in the first sentence. Yudhishthiraha. Yudhishthiraha. धन्यवादः महोदय. यदा वनेचरः, वनेचरः इतोपि अन्यत् उदाहरणमस्ति. वनेचरः, वनं चरति, वनेचरः. इदानीं महोदय, हा वदतु. परमेश्वरः अत्र कर्मधारय समासः अस्ति इति चिन्तयामि. हा, परम ईश्वर उपमानपूर्वपद कर्मधारय. कर्मधारय समासः. न विशेषण, क्षम्यतां, विशेषण पूर्वपद कर्मधारय. विशेषण पूर्वपद कर्मधारय. कर्मधारय, आम्. धन्यवादः. You were telling about Yudhishthiraha, in between it got cut. Oh, no, I was just trying to explain the aluk samasa and kevala samasa. So, vagarthau iva, when there is an iva, when a pada is added to a samasa. क्लेशः वर्तते वा न श्रूयते? मम ध्वनिः न आयाति वा? न महोदय, सम्यक् एव. अस्तु. इव शब्देन स यदा कमपि पदं समस्यते चेत् इव इति अव्ययं भवति. परन्तु यदा अव्ययं भवति तस्मात् पूर्वं तस्य विभक्तिलोपः न भवति. सामान्यरूपेण किं भवति? यदा वयं समासं कुर्मः तदा यदा राज्ञः पुत्रः, राजपुत्रः वयं कुर्मः, तत्र राज्ञः इति षष्ठी विभक्ति अस्ति. तत्र तस्य लोपः भवति राजपुत्रः इति वयं कुर्मः. राजपुत्र इति प्रातिपदिकम्. अत्र किं भवति? वागर्थौ इव. वागर्थौ द्वितीया विभक्ति अस्ति द्विवचने. तर्हि तस्य विभक्ति अत्र अस्ति, तथापि अस्माभिः समासः क्रियते. So these are special samasa which does not fit in all the standard 4 or 5 samasa we have. Avyayi, bhaya, dvandva, bahurihi, and all these types of samasa, it does not fit in that category. It's called kevala samasa. So in this, because of a eva shabda, it is making an avyaya. So it will not change. नमस्ते महोदय. नमस्ते. अहं मीनाक्षी. युधिष्ठिरः भवान् विग्रहवाक्यं कथं भवति विवरणं ददातु. युधिष्ठिरः यदा युधि अस्ति चेत् सप्तमी विभक्ति भवति. तत्र स्थिरः. So he will not fled away while fighting. अस्तु महोदय. यथा वने चरति वनेचरः वयं वदामः खलु. ओके. वने चरति इति वनेचरः. अस्तु महोदय, धन्यवादः. इदानीं वागर्थौ वाक्च अर्थश्च इतरेतर द्वन्द्व समासः. वागर्थौ. Now vagarthau iva, when I have told iva samdena saha yada samasyate chet kevala samasah bhavati. Iva padena sa samasyate avyayam bhavati. Sampruktau akaranta pulling shabda dvitiya vibhakti dvivachanam. Sam upasarga prach dhatu kata pratyaya. Krudanta prach is to be associated. Sam prach kata krudanta shabda bhavati.
सो कृदन्त शब्द अस्ति चेत् द्वितीया विभक्ति तस्य विभक्ति अपि भवति. Now, just because it is the first class, I am giving all this details. From the next class onwards, you have to give me the details. Okay, I will just ask you. Vagartha pratipattaye sampruptau sampruchtha. Vagartha pratipattaye vaksha arthascha vagarthau vagarthayoho pratipattihi. Establish, to firmly establish pratipattihi. Tasyai षष्ठी तत्पुरुष समासः. इकारांत स्त्रीलिंग शब्द चतुर्थी विभक्ति एक वचन. This is the व्याकरण अंश we are doing. We are now trying to identify each word depending on the whether the is a kriyapadam or a namapadam, and if it is a namapadam, then ling, vibhakti, vachana and anta. Now जगतः तकारांत नपुंसकलिंग शब्द षष्ठी विभक्ति एक वचन. जगतः इत्युक्ते भुवनस्य. पितरौ माता च पिता च एकशेष समास. पितरौ ऋकारांत शब्द पुल्लिंग शब्द द्वितीया विभक्ति द्विवचन. वंदे वंद धातु अथवा वदी धातु अभिवादन स्तुत्यो आत्मनेपदी लट उत्तम पुरुष एक वचन. So this way we have to understand each and every shloka, because it will take time. We will not be able to complete more than 2 shlokas in a class. Okay. So I want your participation, active participation. Now Parvati Parameshwarau. Atra akaranta pulling shabda dvitiya vibhakti द्विवचनम. Why द्वितीया विभक्ति? कौ वंदे पार्वती परमेश्वरौ वंदे. अहम कौ वंदे पार्वती परमेश्वरौ वंदे. That is why द्वितीया विभक्ति. पार्वती. Now how does Parvati came? पर्वतस्य अपत्यम स्त्री तद्धित प्रत्यय. पार्वती अण प्रत्यय. अनन्तरं ङि प्रत्यय स्त्री प्रत्यय. स्त्रीत्वं द्योतयितुं ङि प्रत्यय. परमेश्वरः परमः ईश्वरः विशेषण पूर्वपद कर्मधारय समासः. Because Parama is acting as a Visheshana to Ishvara. So Visheshana Purvapada Karmadharaya. Because Purva Visheshana is just acting, is standing in the beginning before the main Visheshya. So it is Purvapada Karmadharaya. Now Parvati Parameshwaro Parvati cha Parameshwarascha itaretar dvandva samasa. Now as I told you before, there are 3 different meaning done by the Vidvamsaha. Parvatipaha Rameshwaraha. Parvatipa Rameshwaro. Yaha Parvatim Pati Saha Parvatipaha athva Shivaha Ramayaha Ishwaraha Rameshwaraha Vishnu. Idanim Parvati Paraha मेश्वरौ. पार्वती एव परा. परा इत्युक्ते श्रेष्ठा. यस्य कृते सः शिव शिवः. मायाः ईश्वरः मेश्वरः विष्णुः. अस्तु. पार्वती परमेश्वरौ पार्वती च परमेश्वरश्च इतरेतर द्वन्द्व समास. पुनः पार्वतीप रमेश्वरौ रमायाः ईश्वरौ पार्वती परः मेश्वरौ. त्रयापि द्वन्द्व समासः भवति, परन्तु विग्रहवाक्यं भिन्नानि अस्ति. इदानीं अलङ्कारः. पूर्णोपमा इति अलङ्कारः. येन यैः अलङ्काराः पठिताः कोविदस्तरे अयं विषयः ते ज्ञातुं शक्नुवन्ति. पूर्णोपमा. पूर्णोपमा इत्युक्ते चत्वारः पदा चतुर्णां पदानि सन्ति तत्र. उपमानम् उपमेय साधारण धर्म तथा उपमावाचक शब्दः. So there are 4 types of words which defines an upama. Upamanam, first is the person is or the thing is connected with whom. So first is vak and artha.
Upameya is the to which thing is connected, which is connected with the Upmanam, Parvati and Parameshwara. So Parvati and Parameshwara are like Vaka and Artha. Now, how they are connected with each other? Sadharan dharma kim sampruptau. As Vaka and Artha are together, attached together, Parvati and Parameshwara also are attached together. So this is the common dharma, sadharan dharma, sampruktam, nitya yuktatvam, sambandha. Vachaka shabda ityukte iva iti vachak shabda asti. So all four are mentioned in this shloka. So this is purnopama. If one of them is not mentioned, we have to take it as a luktopama. छन्दः अनुष्ठुप् श्लोकः येन छन्दस् पठितवन्तः ते ज्ञातुं शक्नुवन्ति. So there are different Lakhu Guru, and I'm not going into these details because it will confuse many people if they are not understood, not studied the Chandas. So एतावत् पर्यन्तं प्रथमश्लोकस्य अध्ययनम् अस्माभिः समाप्तम्. किमपि श्लोक किमपि अस्य अस्मिन् सन्देहः वर्तते चेत् किमपि कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति इदानीम्. अस्ति वा प्रश्नः? Have I gone too fast? न महोदय, नास्ति महोदय. न सर्वे अवगन्तुं शक्नुवन्ति इति मन्ये. सम्यक्. आं महोदय. Wonderful class. Can you tell the summary of the shloka in English, sir? So I am taking it. Okay. So my first request to all of you. So although I am explaining in English or in Hindi, just try to grasp the meaning in Sanskritam itself. Because as we are growing in the Sanskritam, we have to try and understand the meaning in Sanskritam itself, right? Atra pashyatu vagartha viva sampruktau vagartha pratipattaye jagatah pitarau vande Parvati Parameshwarau. So I am bowing down, athva aham pranamami. So whom I am bowing down to? Parvati and Parameshwara, or Uma and Shiva. Who are they? They are the Mata and Pita of the whole world. And ki trishautau. So how they are connected? Vagartha viva sampruktau. So as just like word and meanings are attached with each other, you cannot differentiate between word and a meaning. So when there is a word, it has to have a meaning behind it. Otherwise, it is of no use. So like Vaka and Artha are attached together, similarly, Parvati and Parameshwara, Shiva and Shakti are attached together. And I am bowing down to them, both of them together, who are the parents or the Mata or Pita of the whole universe. And why I am bowing down to them? Vagartha Pratipattaye. So as I'm going to write a very huge Mahakavyam, and for that I require the power of the Shabda Gnanam Avashakam, Artha Gnanam Api Avashakam. So for that Pratipatti, Bhaktipatti, to establish firmly, for that establishment, I am bowing down to Parvati and Parameshwara, who are like parents of the whole world and who are attached like word and the meaning. Avagachyati va? Answer. Thank you. आं महोदय. स्वागतम्. अन्य कोऽपि प्रश्नः? नास्ति चेत् वयं विरमामः. अग्रिम रविवासरे पुनः श्लोकानाम् अध्ययनं भवति. द्वितीयश्लोकस्य तृतीयश्लोकस्य अध्ययनं भविष्यति. यदा पारयामः चेत् चतुर्थ अपि स्वीकुर्मः.
किञ्चित् त्वरया गच्छामः बहूनां श्लोकानाम् अध्ययनम् अस्माभिः क्रियमाणम् अस्ति प्रथमं श्लोकम् आसीत् चेत् किञ्चित् त्वरया मया न गता if you have seen that I have gone too fast, I'm extremely sorry for that. You can just see the recording and try to understand. And if you still have any problem, you can write to me or you can ask me in the next class. Okay. न महोदय सम्यक् सम्यक् इदं अयं श्लोकः बहु प्रसिद्धः श्लोकः अस्ति so I found this shloka in many songs also, like film songs also, some I don't recollect the name. Kamala Hasan was dancing and with this. The tune was also done by Mr. Ilayaraja. It was very nice. It is very nice. It is very nice. Okay. Thank you so much. अस्ति पूर्वं गीतवती खलु पूर्वम् एकं क्लास् वर्गे गीतवती. You can sing, madam. You can sing that. अद्यापि गातुं शक्नोति. वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरो जगतः पितरौ वन्दे पार्वती परमेश्वरो. धन्यवादः. See the difference in Parvati Parameshwaro and Parvati Parameshwaro. See the difference here. Yeah. Ma'oday.